எப்படி இந்த காலேஜு யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராமை இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்க்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே, ஹர ஹர மகாதேவ. अथ सप्तमाष्टके सप्तमोऽध्यायः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। निवर्तध्वं वर्तध्वं मा मानु अनुगत गातास्मान् अस्मान् श्रीशक्त श्रीशक्तरेवतीः सिसक्तेति सिसक्त रेवतीरिति रेवतीः अग्नेशो मा पुनर्वसु पुनर्वसु अस्मे पुनर्वसु इति पुनः वसु अस्मे धारयतम् अस्मे इत्यस्मे धारयतम् रयिम् रयमिति रयिम् पुनरेनाः येनानि निवर्तय वर्तय पुनः पुनरेनाः येनानि न्याकुरु आकुरु कुर्विति कुरु इन्द्रायेणाः येनानि नियच्छतु यच्छत्वग्निः अग्निरेनाः येना उपाजातु उपाजत्वित्युप आजातु पुनरेताः एतानि निवर्तन्ताम् वर्तन्तामस्मिन् अस्मिन् पुष्यन्तु पुष्यन्तु गोपहतौ गोपाताविति गोपातौ इहैव एवाग्ने अग्नेनि निधारय धारयेह इह तिष्ठतु तिष्ठतु या रयिः रयिरिति रयिः यन्नियानम् नियानं न्ययानं नियानमिति नियानं न्ययानं संज्ञानं यजानमिति नि अजानं संज्ञानं यत् संज्ञानमिति संज्ञानं यत्परायणं परायणमिति परायणम् आवर्तनं निवर्तनम् आवर्तनमित्यावर्तनं निवर्तनं यः निवर्तनमिति निवर्तनं यो गोपाः गोपा अपि तं तं हुवे हुव इति हुवे य उदानट् उदानड्व्ययानम् उदानलित्युत आनाट् व्ययानं यः व्ययानमिति वि अयानं य उदानट् उदानट्परायणम् उदानलित्युत आनट् परायणमिति परा अयानम् आवर्तनं निवर्तनम् आवर्तनमित्यावर्तनम् निवर्तनमपि निवर्तनमिति निवर्तनम् अपि गोपाः गोपानि निवर्तताम् वर्ततामिति वर्तताम् आनिवर्त निवर्तनी निवर्तेति निवर्त निवर्तय वर्तय पुनः पुनर्णः न इन्द्र इन्द्रगाः गादेहि देहीति देहि जीवाभिर्भुनजामहि भुनजामः चिति भुनजामहि परीवः वो विश्वदाः विश्वतो दधे तथा ऊर्जा ऊर्जा घृतेन घृतेन पयसा पयसेति पयसा ये देवाः देवाः के च यज्ञियाः यज्ञियास्ते ते रय्या रय्यासं संसृजन्तु सृजन्तु नः नजति नः आनिवर्तन निवर्तन वर्तय निवर्तनेति निवर्तन वर्तयनि निनिवर्तन निवर्तन वर्तय निवर्तनेति निवर्तन वर्तयेति वर्तय भूम्याश्चतस्रः चतस्रः प्रदिशाः प्रदिशस्ताभ्याः प्रदिश इति प्रदिशाः ताभ्या येनाः येनानि निवर्तय वर्तयेति वर्तय भद्रन्नो अपि वातयमनाः अग्निमीळे ईळे भुजाम् भुजाम् यविष्ठम् शासा मित्रम् दुर्धरीतुमिति दुर्धरीतुम् यस्य धर्मन् स्वाहा स्वा अरेणीः येने सपर्यन्ति मातुरोधाः ऊधयित्यूधाः यमासा आसा कृपणीलम् भासागेतुम् कृपणीलमिति कृपणीलम् भासागेतुम् वर्धयन्ति भासागेतुमिति भासागेतुम् वर्धयन्तीति वर्धयन्ति भ्राजाते श्रेणीदन्निति श्रेणीदन् अर्यो विशाम् गातुरेति यदि प्रयद् यदानट् आनड्दिवः दिवो अन्तानित्यन्तान् कविरभ्रम् अभ्रम् दीद्यानः दीद्यान इति दीद्यानः जुषद्धव्या हव्या मानुषस्योर्ध्वः ऊर्ध्वस्तस्थौ तस्थावृभ्वा यज्ञे इति यज्ञे मिन्वन् सद्म पुरः पुरजेति येतीत्येति स हि क्षेमाः क्षेमो हविः हविर्यज्ञः यज्ञसृष्टित् इदस्य अस्य गातुरेति येतीत्येति अग्निम् देवा वाशीमन्तमिति वाशीमन्तम् यज्ञासहम् दुवाः यज्ञसहमिति यज्ञसहम् दुवा इषेऽग्निम् पूर्वस्य शेवस्येति शेवस्य अद्रे सूनुमायुम् आयुमा आहुरित्या आहुः नरो ये के च चास्मद् अस्मदाविश्वा विश्वेत् इत्ते ते वाम आस्युः सुहृदिस्युः अग्निम् हविषा वर्धन्त इति वर्धन्तः कृष्णश्वेतः श्वेतो ओरुषः अरुषो यामो अस्य ब्रध्न रुद्र उत शोणाः शोणो यशस्वानिति यशस्वान् हिरण्यरूपम् जनेता हिरण्यरूपमिति हिरण्यरूपम् जनेता जजानेति जजान एवा ते अग्ने विमदो मनीषाम् विमद इति विमदः मनीषामूर्जाः ऊर्जो नपादमृतेभिः सजोषाः सजोषा इति सजोषाः गिर आवक्षत् वक्षत्सुमतीः सुमतीरीजानः सुमतीरिति सुमतीः यान इषमोर्जम् ऊर्जम् सुक्षितिम् विश्वम् सुक्षितिमिति सुक्षितिम् विश्वमाभाः आभाः अभारित्याभाः अग्निम् न सुवृत्तिभिर्होतारम् सुवृत्तिभिरिति सुवृत्तिभिः होतारम् त्वा वृणीमह इति वृणीमहे यज्ञाय स्तीर्णबर्हिषे इति स्तीर्णबर्हिषे विवाह वो मदे शीरम् पावकशोचिषम् विवक्षसे पावकशोचिषमिति पावकशोचिषम् विवक्षस इति विवक्षसे त्वामुते ॐ इत्यो ते स्वाभुवाः स्वाभुवः शुम्भन्ति स्वाभुव इति स्वाभुवाः शुम्भन्त्यश्वराधसः। अश्वराधस इत्यश्वराधसः वेदि त्वामुपसेचानि उपसेचानि उपसेचनीत्युपसेचानि विवो मदर्जी इतिरग्ने अग्न आहुतिः आहुतिर्विवक्षसे आहुतिरित्याहुतिः विवक्षस इति विवक्षसे त्वे धर्माणाः त्वे इति त्वे धर्माण आसते आसते जुहोभिः जुहोभिः सिञ्चतेरेव सिञ्चतेरिवेति सिञ्चतेः इव कृष्णारूपाणि रूपाण्यर्जुना अर्जुनावि विवो मदे विश्वा अधिश्रियाः श्रियो अधिशे धिषे विवक्षसे विवक्षस इति विवक्षसे यमग्ने अग्ने मन्यासे मन्यासे रजम् रजम् सहसावन्नमर्त्य सहसावन्निति सहसावन् अमर्त्येत्यामर्त्य तमानाः आनाः नो वाजसादये वि वाजसादय इति वाजसादये विवो मदे यज्ञेषु चित्रम् चित्रमाभार आभार भरा विवक्षसे विवक्षस इति विवक्षसे अग्निर्जातः जातो अथर्वणा विदत् विदद्विश्वानि विश्वानि काव्या काव्येति काव्या भवद्दूतः दूतो विवस्वातः विवस्वातो विवो मदे प्रियो यमस्य काम्याः काम्यो विवक्षसे विवक्षत इति विवक्षसे त्वां यज्ञेषु यज्ञेष्वीळते ईळतेऽग्ने अग्ने प्रयति प्रयत्यध्वरे प्रयतेति प्रयति अध्वर इत्यध्वरे त्वं वसोऽणि काम्या काम्यावि विवो मदे विश्वा दधासि दधासि दाशुषे विवक्षसे विवक्षसे इति विवक्षसे त्वां यज्ञेष्वृत्विजं चारुमग्ने अग्नेनि निषेदिरे सेदिर इति सेदिरे घृतप्रातीकं मनुषः घृतप्रातीकमिति घृतप्रातीकं मनुषो विवो मदे शुक्रं चेतिष्ठमक्षभिः अक्षभिर्विवक्षसे अक्षभिरित्यक्षभिः विवक्षसे इति विवक्षसे अग्ने शुक्रेण शोचिषा शोचिषोरु उरुप्राथयसे पृथयसे बृहत् बृहदिति बृहत् अभिक्रन्दन् वृषायसे अभिक्रन्दन्नित्यभिक्रन्दन् वृषायसे वृषयसेति वृषयसे विवो मदे गर्भं दधासि दधासि जामिषु विवक्षसे विवक्षसे इति विवक्षसे कुहः श्रुतः श्रुत इन्द्रः इन्द्रः कस्मिन् अद्य जने मित्रः मित्रो न श्रूयते श्रूयत इति श्रूयते ऋषीणां वा यः क्षये गुहा वा चर्गृषे गिरा गिरेति गिरा यः श्रुतः श्रुत इन्द्रः इन्द्रो अस्मे अद्य अस्मे इत्यस्मे अद्य स्तवे वज्री वज्रजेषमः ऋजेषमयित्रजेषमः मित्रो न यः यो जनेषु जनेष्वायशाः आयशाः यशश्चक्रे असाम्या महो यः यस्पतिः पतिः शवासो असामि असाम्यामहः आमहः महो नृम्णस्य तोतुजिरिति तोतुजिः भर्ता वज्रस्य धृष्णोः पिता पुत्रमिव प्रियम् पुत्रमिवेति पुत्रम् इव प्रियमिति प्रियम् युजानो अश्वा वातस्य धुनी देवः धुनी इति धुनी देवो देवस्य वज्रिव इति वज्रिवः स्यन्ता पथा विरुक्माता सृजानस्तोषि स्तोष्यध्वानः अध्वान इत्यध्वानः त्वं त्याचीत् चिद्वातस्य अश्वागाः आगाः अगारुज्रा रुज्रात्मना मना वहध्यै वहध्या यति वहध्यै ययोर्देवः देवो न मर्त्याः मर्त्यो यन्ता नगीः नगिर्विदाय्याः विदाय्य इति विदाय्याः। अधग्मन्दा मन्दोशना उशना पृच्छते वा वाङ्गदर्थ कदर्थानः कदर्थेति गद् अर्थ न आगृहम् गृहमिति गृहम् आजग्मधुः जग्मधुः परागात् दिवः दिवश्च जग्मः मश्च च मर्त्यम् मर्त्यमिति मर्त्यम् आनाः न इन्द्र पृक्षसे अस्माकम् ब्रह्मोद्यहतम् उद्यतमित्युद्यहतम् तत्त्वा याचामहे वाह अवः शुष्णम् यद्धन् हन्नमा आनुषम् अमा आनुषमित्यमा आनुषम् अकर्मादस्योः दस्योरभि अभिनाः नो अमन्तुरन्यव्रातः अन्यव्रातो अमा आनुषः अन्यव्रात इत्यन्यव्रातः अमा आनुष इत्यमा आनुषः त्वं तस्य अमित्रहन् वधाः अमित्रहन्नित्यामित्रहन् वधर्दासस्य दम्भयेति दम्भय त्वन्नाः न इन्द्र शूरशूरैः शूरैरुत उत त्वोता आसो बर्हणा त्वोता आस इति त्वा ऊतासः बर्हनेति बर्हणा पुरुत्रा ते पुरुत्रेति पुरुत्रा ते विपूर्तयाः पूर्तयो नवन्त क्षोणयाः क्षोणयो यथेति यथा त्वं तान् वृत्रहत्ये चोदयः वृत्रहत्य इति वृत्रहत्ये चोदयो नृन् कार्पाणे शूरवज्रिवः वज्रिव इति वज्रिवः गुहा यदि कवीनाम् विशाम् नक्षत्रशवसामिति नक्षत्रशवसाम् मक्षूता ता ते त इन्द्रदानाप्नासः दानाप्नास आक्षाणे दानाप्नास इति दान अप्नसः आक्षाणे शूरवज्रिवः वज्रिव इति वज्रिवः यद्धा शुष्णस्य दम्भयो जातम् विश्वम् सयावाभिरिति सयावभिः मा अगुध्र्यागिन्द्र शूरवस्वीः वस्वीरस्मे भूवन् अस्मे इत्यस्मे भुवन्नभिष्टायः अभिष्टाय इत्यभिष्टायः वयम् वायमिति वयम् वायम् त आसाम् सुम्ने स्याम वज्रिव इति वज्रिवः अस्मे इत्यस्मे ता ते त इन्द्र सन्तु सत्या अहिं सन्धिरुपस्पृशाः उपस्पृश इत्युपस्पृशाः विद्यामयासा यासाम् भुजाः भुजो धेनूनाम् न वज्रिवः वज्रवजति वज्रिवः अहस्तायत् यदपदी अपदी वर्धादक्षाः क्षाश्रुतिभिः श्रुतिभिर्वेद्यानाम् वेद्यानामिति वेद्यानाम् शुष्णम् परिप्रदक्षिणिद् प्रदक्षिणिदि प्रदक्षिणिद् विश्वायावेनि विश्वायावयति विश्व आयवे शिष्णथ इति शिष्णथः विबा विभेदिन्द्रशूरसोमम् मारीशन्यः ऋषन्यो वसवान वसोः वसुः सन्निति सन् तत्र आयस्व राजस्व गृणतो मघोनाः मघोनो महः महश्च च राजः राजो रेवताः रेवतस्कृधि कृधीनः नजति हितः यदा आमह इन्द्रम् वज्रादक्षिणम् हरीणाम् वज्रादक्षिणमिति वज्रदक्षिणम् हरीणाम् रथ्याम् विव्रातानामिति विव्रातानाम् प्रश्मश्रु श्मश्रुतो धूपत् दोधोपदोर्ध्वथा ऊर्ध्वथा अभूत् ऊर्ध्वथेत्यूर्ध्वथा भूद्वि सेनाभिः सेनाभिर्दयामानः दयामानो वि विराधसा राधसेति राधसा। हरिनो हरि इति हरि वस्य अस्य या वने वने विदे विदे वसु वस्विन्द्राः इन्द्रो मघैः मघैर्मघवा मघवा वृत्रः मघवेति मघवा वृत्रः भुवत् वृत्रहेति वृत्रः भुवदति भुवत् प्रभुर्वाजाः वाजार्भुक्षाः ऋभुक्षाः पत्यते पत्यते शवाः शवो वा अवक्ष्णोमि क्ष्णोमि दासस्य दातस्य नाम चित् चिदिति चित् यदा वज्रम् हिरण्यम् हिरण्यमित् इदथ अथा रथम् हरि हरियम् हरि इति हरि यमस्य अस्य वहातः वहातो विसूरिभिः सूरिभिरिति सूरिभिः आतिष्ठति तिष्ठति मघवा मघवा सनश्रुतः मघवेति मघवा सनश्रुत इन्द्राः सनश्रुत इति सनश्रुतः इन्द्रो वाजस्य दीर्घश्रावसः दीर्घश्रावतस्पतिः दीर्घश्रावतजिते दीर्घश्रावतः पतिरिति पतिः सोऽचीत् सो इति सो छिन्नो न वृष्टिः वृष्टिर्योध्या योध्या स्वा स्वासजा सचाङ् इन्द्राः इन्द्रश्मश्रूणि श्मश्रूणि हरीता हरीताभि अभिपृष्णुते पृष्णुरजति पृष्णुते अवावेति वेति सुक्षयम् सुक्षयम् सुते सुक्षयमिति सुक्षयम् सुते मधु मधूत् उदित् युद्धो ओणोति धूनोति वाताः वातो यथा यथा वनम् वनमिति वनम् यो वाचा विवाचः विवाचो मृध्रवाचः मृध्रवाचः पुरु मृध्रवाचजिते मृध्रवाचः पुरु सहस्रा सहस्राशीवा अशीवा जघान जघानेति जघान तत्तदिदस्य पुंस्यं गृणीमसि पिते वयः पिते पिता इव यस्तवीषीं तवीषीं वावृधे शवाः ववृध इति ववृधे शव इति शवाः स्तोमन्ते त इन्द्र विमदाः विमदा अजीजनन् विमदा इति विमदाः अजीजनन्नपूर्व्यम् अपूर्व्यम् पुरुतमम् सुदानवे पुरुतममिति पुरुतमम् सुदानावजति सुदानवे विद्माहि ह्यस्य अस्य भोजनमिनस्य इनस्य यत् यदा पशुम् आपशुम् पशुन्न न गोपाः गोपाः करामहे करामः इति करामहे मा गर्णः न येना सख्या सख्यावि यौषुः यौषुस्तव तव च चेन्द्र इन्द्रविमदस्य विमदस्य च विमदस्येति विमदस्य च ऋषेः ऋषेरित्यृषेः विद्माहि हिते ते प्रमातिम् देव प्रमातिमिति प्रमातिम् देव जामिवदस्मे जामिवदति जामिवद अस्मे ते सन्तु सख्या शिवानि इन्द्र सोमम् सोमामिमम् इमम् पिब पिब मधोमन्तम् चमो मधोमन्तमिति मधुमन्तम् चमो सुतम् चमो इति चमो सुतमिति सुतम् अस्मे रयिन्निधारय विभो मदे सहस्रिणम् पुरूवसो विवक्षसे पुरुवसो इति पुरुवसो विवक्षस इति विवक्षसे त्वां यज्ञेभिरुक्थैः उक्थैरुप उपाहव्येभिः हव्येभिरीमहे ईमह इति ईमहे शचीपते शचीनां शचीपत इति शचीपते शचीनां विवो मदे श्रेष्ठन्नः नो देहि वार्यं विवक्षसे विवक्षत इति विवक्षसे यस्पतिः पतिर्वार्याणां वार्याणामसि असि रध्रस्य चोदिता चोदितेति चोदिता इन्द्रस्तोतॄणां स्तोतॄणामाविता अवितावि विवो मदे द्विषोणाः नः पाहि पाह्यंहासः अंहासो विवक्षसे विवक्षस इति विवक्षसे युवं शक्रा मायाविना समीची मायाविनेति मायाविना समीचीनिः समीची इति साम् ईची निरामन्थतम्। अमन्थदमित्यामन्थदम् विमतेन यत् विमतेनेति विमतेन यदि ईळिता ईळिता नासत्या निरमन्थतम् निरमन्थतमिति निः अमन्थतम् विश्वे देवाः देवा अकृपन्त समीच्योः समीच्योर्निष्पतन्त्योः समीच्योरिति सामीच्योः निष्पतन्त्योरिति निः पतन्त्योः नासत्यावब्रुवन् अब्रुवन् देवाः देवाः पुनः पुनरावाहतात् आवाहतात् वहतादिति इतीतीति मधो मन्मे मधो मदति मधो मद ते पराजानम् पराजानम् मधो मद पराजानपिति परा अजानम् मधो मत्पुनः मधो मदति मधो मद पुनराजानम् आयानमित्या अजानम् तानाः नो देवा देवा देवताया देवताया युवम् युवम् मधो मतः मधो मतस्कृतम् मधो मद इति मधो मतः कृतमिति कृतम् भद्रन्नाः नो अपि वादय वादयमनाः मनो दक्षम् दक्षमुत उत क्रतुम् क्रतुमिति क्रतुम् अधा ते सख्ये सख्ये अन्धसः अन्धसो विवो मतेरनन् गावाः गावो न यवासे यवासे विवक्षसे विवक्षस इति विवक्षसे हृदि स्पृशस्ते हृदि स्पृश इति हृदि स्पृशाः आसते विश्वे एषु सोम सोमधामासु धामस्विधामसु अधा कामा आह कामा आ इमे इमे मम मम विवो मदे वितिष्ठन्ते तिष्ठन्ते वसूयवाः वसूयवो विवक्षसे वसूयव इति वसूयवाः विवक्षस इति विवक्षसे उत व्रतानि व्रतानि सोम सोमते ते प्राहम् अहम् मीनामि मिनामि पाक्या पाक्येति पाक्या अधा पितेव पितेव सूनवे पितेवेति पिता इव सूनवेवि विवो मदे मृळानाः नो अभिजित् चिद्वधात् वधात् विवक्षसे विवक्षस इति विवक्षसे समुप्र ओं इत्यों प्रयन्ति यन्ति धीतजाः धीतजः सर्गा आसः सर्गा आसोऽवतान् इव अवतानि वेत्यवतान् इव कृतन्नः न सोम सोम जीवसे जीवसेऽपि विवो मदे धारजा चमसां इव चमसां इव विवक्षसे चमसा निवेति चमसान् इव विवक्षसे इति विवक्षसे तपत्ये ये सोम सोमशक्तिभिः शक्तिभिर्निका आमासः शक्तिभिरिति शक्तिभिः निका आमासो वि निका आमास इति निका आमासः वृन्विरे ऋण्विर इत्यृण्विरे गृत्सस्य धीराः धीरा आस्तवसाः तवसो वि विवो मदे व्रजम् गोमन्तम् गोमन्तमश्विनम् गोमन्तमिति गोमन्तम् अश्विनम् विवक्षसे विवक्षस इति विवक्षसे पशुन्नाः न सोम सोमरक्षसि रक्षसि पुरुत्रा पुरुत्रा विष्ठेदम् पुरुत्रेति पुरुत्रा विष्ठेदम् जगत् विस्थितमिति विस्थितम् जगदिति जगत् समागृह्णोषि जीवसे समागृह्णोषीति सम् आगृह्णोषि जीवसे विवो मदे विश्वा सम्पश्यन् सम्पश्यन् भुवाना सम्पश्यन्निति सम्पश्यन् भुवाना विवक्षसे विवक्षसे इति विवक्षसे त्वन्नाः न सोम सोम विश्वदाः विश्वदो गोपाः गोपा अदाभ्यः अदाभ्यो भव भवेति भव सेध राजन् राजन्नप अपसृधाः सृधो विवो मदे मानाः नो दुःशंसाः दुःशंसा ईशत दुःशंस इति दुःशंसाः ईशता विवक्षसे विवक्षस इति विवक्षसे त्वन्नः सोम सुक्रतुर्वयोधेयाय सुक्रतुरिति सुक्रतोः वयोधेयाय जागृहि वयोधेयायेति वयः धेयाय जागृहीति जागृहि क्षेत्रवित्तारो मनोषः क्षेत्रवित्तार इति क्षेत्रवित्तारः मनोषो विवो मदे द्रुहोणाः नः पाहि पाह्यंहासः अंहासो विवक्षसे विवक्षस इति विवक्षसे त्वन्नाः नो वृत्रहन्तमेन्द्रस्य। वृत्रहन्तमेति वृत्रहन्तम इन्द्रस्येन्दो इन्दो शिवः इन्दो इति इन्दो शिवः सखा सखेति सखा यत्सीं सीं हवन्ते हवन्ते समिथे समिथे वि समिथ इति संहिते विवो मदे युध्यमानास्तोकसा आदौ विवक्षसे तोकसा आताविति तोका सा आहतौ विवक्षस इति विवक्षसे अयं घसः स दुरः दुरो मदाः मद इन्द्रस्य वर्धत वर्धत प्रियः प्रिय इति प्रियः अयं कक्षीवादः कक्षीवादो महः महो विवो मदे मतिं विप्रस्य वर्धयत् वर्धयद्विवक्षसे विवक्षस इति विवक्षसे अयं विप्राय दाशुषे वाजान् इयर्ति गोमातः गोमात इति गोमातः अयं सप्तभ्य आवरम् सप्तभ्य इति सप्तभ्यः आवरम् वरं विवो मदे प्रान्धम् अन्धम् श्रोणम् च तारिषत् विवक्षसे विवक्षसे इति विवक्षसे प्रहि यच्छ अच्छा आमनीषाः मनीषा स्वार्हा यन्ति नियुताः नियुत इति नियुताः प्रदस्रा नियुद्राथः पूषा नियुद्राथ इति नियुद्राथः पूषा अविष्टु माहीनः माहीन इति माहीनः यस्य यन्माहित्वम् महित्वम् वाताप्यम् महित्वमिति महित्वम् वाताप्यमयम् अयम् जनाः जन इति जनाः विप्र आवं सत् वंसद्धीतिभिः धीतिभिश्चिकेत धीतिभिरिति धीतिभिः चिकेत सुष्टुतीनाम् सुस्तुतीनामिति सुस्तुतीनाम् सवेद वेद सुष्टुतीनामिन्दोः सुस्तुतीनामिति सुस्तुतीनाम् इन्दुर्न न पूषा वृषा वृषेति वृषा अभिप्सुराः सुरः पृषायति व्रजन्नाः न आप्रोषायति पृषायतेति पृषायते मंसेमहि त्वा वयमस्माकम् देव पूषन्निति पूषन् मदीनाम् च साधनम् विप्राणाम् च चाधवम् आधवमित्या आधवम् प्रत्यर्धिर्यज्ञानाम् प्रत्यर्धिरिति प्रति अर्धिः यज्ञानामश्वहयः अश्वहयो रथानाम् अश्वहय इत्यश्वहयः रथानामिति रथानाम् ऋषिः सः स यः यो मनुर्हितो विप्रस्य मनुर्हित इति मनोः हितः विप्रस्य यावयत्सखः यवयत्सख इति यवयत्सखः आधीशमाणायाः पतिः आधीशमाणाया इत्याधीशमाणायाः पतिः शुचाया अश्च शुचस्य च चेति च वासो वायो वीनाम् वासो वाय इति वासः वायः अवीनामावासांसि वासांसि मर्मृजत् मर्मृजत् इनो वाजानाम् पतिः पतिरिणः इनः पुष्टीनाम् सखा सखेति सखा प्रश्मश्रो श्मश्रो हर्यतः हर्यतो दोधोद् दोधोद्वि विवृथा वृथायः यो अदाभ्य इत्यदाभ्यः आते ते रथस्य पूषन्नदाः अजाधुरम् धुरम् ववृत्युरिति ववृत्युः विश्वस्यार्थिनः अर्थिनः सखा सनोजाः सनोजा अनापच्युतः सनोजा इति सनः जाः अनापच्युत इत्यनापच्युतः अस्माकमूर्जा ऊर्जा रथम् पूषा अविष्टो माहीन इति माहीनः भुवद्वाजानाम् वृधः इमन्नाः न शृणवद्धवम् हवमिति हवम् असत्सु सुमे मे जरितः सः जरितरिति जरितः साभिवेगः। अभिवेगो यत् अभिवेगयत्याभिवेगः यत्सुन्वते सुन्वते यजमानाय शिक्षम् शिक्षमिति शिक्षम् अनाशीर्दामहम् अनाशीर्दामित्यनाशीः ताम् अहमस्मि अस्मि प्रहन्ता सत्यद्भृतम् प्रहन्तेति प्रहन्ता सत्यद्भृतम् वृजनायन्तम् सत्यद्भृतमिति सत्यद्भृतम् वृजनायन्तमाभुम् वृजनयन्तमिति वृजनायन्तम् आभुमित्याभुम् यदीत् इदहम् अहं युधये सन्नयानि सन्नयान्यदे एवयोन् सन्नयानीति संनयानि अदे एवयोन् तन्वा अदे एवयोनित्यदे एव योन् तन्वा आशुषुजानान् शोषोजानानिति शोषोजानान् अमादे ते तुम्रम् वृषभम् पचानि तीव्रम् सुतम् पञ्चदशन्नि पञ्चदशमिति पञ्चदशम् निषिञ्चम् सिञ्चमिति सिञ्चम् नाहम् अहन्तम् तं वेदयः ययिति इति ब्रवीति ब्रवीत्यदे एव योन् अदे एव योन् समराणे अदे एव योनित्यदे एव योन् समराणे जघन्वान् समराण इति समराणे जघन्वानिति जघन्वान् यदा वाख्यात् अवाख्यत् समराणम् अवाख्यदित्यव अख्यात् समराणमृघा आवत् समराणमिति समराणम् मृघा आवदात् आदित् युद्ध हमे मे वृषभा प्रब्रुवन्ति ब्रुवन्तीति ब्रुवन्ति यदज्ञा आदेषु वृजनेष्वासम् आसं विश्वे सतः सुतो मघवा आनो मे मघवा आनगिति मघवा आनः आसन्नित्या आसन् जिनामि वा वेद यत्क्षेमे क्षेम आसन्तम् सन्तमाभुम् आभुम् प्रतम् तं क्षीणाम् पर्वते पादगृह्येति पादगृह्य न वै वा उमाम् ओङ्गित्यो माम् वृजने वारयन्ते न पर्वतासो यदहम् अहम् मनस्य इति मनस्ये मम स्वनात् कृतकर्णो भजाते कृतकर्णजति कृतकर्णाः भजात एव एवेत् इदनो अनुद्योन् द्योन् किरणः समे एजात् एतादित्ये एजात् दर्शन्नो अत्र श्रुतपान् अनिन्द्रान् श्रुतपानिति श्रुतपान् अनिन्द्रान् वा आहुक्षदाः बाहुक्षदः शरावे बाहुक्षदजति बाहुक्षदाः शरावे पत्यमानानिति पत्यमानान् घृषं वा ये निदुः सखा आयमधि अध्यूनो ओङ्गित्यो वे एषु पवजो उपवृत्युरिति उपवृत्युः अभूर्वौक्षीः ओङ्गित्यो औक्षीर्वि यो आयुः ओङ्गित्यो आयोरानट् आनड्दर्शात् दर्शन्नो नु पूर्वाः पूर्वो अपरः अपरो नो न दर्शत् दर्शतिति हि दर्शत् द्वे पवस्ते द्वे इति द्वे पवस्ते परि पवस्ते इति पवस्ते परितम् तन्न न भूतः भूतो यः यो अस्य पारे रजासो विवेश विवेशेति विवेश गावो यवम् प्रयोता अर्यः प्रयोता इति प्रयोताः अर्यो अक्षन्ताः ता अपश्यम् सह गोपाः शरन्तीः सह गोपा इति सह गोपाः चरन्तीरिति चरन्तीः हवा इदर्यः अर्यो अभिताः अभितः समा आयन् कियादासु आसु स्वपादिश्छन्दजाते स्वपादिरिति स्वपादिः छन्दजात इति छन्दजाते। संयद् यद्वयं यवसादाः यवसादो जनानां यवसाद इति यवसादाः जनानामहम् अहं यवादाः यवाद उर्वज्रे यवादजिति यवादाः उर्वज्रे अन्तः उर्वज्र इत्योरु अज्रे अन्तरित्यन्तः अत्र आयुक्तः युक्तो अवसातारम् अवसातारमिच्छात् अवसातारमित्यवसातारम् इच्छादथो अथो अयुक्तम् अथो इत्यथो अयुक्तं युनजत् युनजद्ववन्वान् ववन्वानिति ववन्वान् अत्रेत् इदो मे ओङ्गित्यो मे मंससे मंससे सत्यम् सत्यमुक्तम् उक्तम् द्विपाद द्विपाच्च द्विपादिति द्विपाद च यद् यच्चतुष्पाद चतुष्पात् संसृजानि चतुःपादिति चतुःपाद संसृजानीति संसृजानि स्त्रीभिर्यः यो अत्र अत्र वृषाणम् वृषाणम् पृतन्यात् पृतन्यादयुद्धः अयुद्धो अस्य अस्य वि विभाजानि भजानि वेदाः वेद इति वेदाः यस्य अनक्षा अनक्षा दुहिता दुहिता जातो जात्वास आसकः कस्ताम् ताम् विद्वान् विद्वान् अभिमन्याते मन्याते अन्धाम् अन्धामित्यन्धाम् कतरो मेनिम् मेनिम् प्रति प्रतिदम् तम् मोचाते मुचातेजः ययीं ईं वः आतेजः ययीं ईं वा वरेयात् वरेयादिति वरेयात् कियाति योषा योषा अमर्यतः मर्यतो वधूयोः वधूयोः परिप्रीता वधूयोरिति वधूयोः परिप्रीता पन्यासा परिप्रीतेति परिप्रीता पन्यासा वार्येण वार्येणेति वार्येण भद्रा वधूः वधोर्भवति भवति चत् यः सुपेशा आह सुपेशा अस्वयम् सुपेशा इति सुपेशा आह स्वयं सा मित्रम् मित्रम् वनुते वनुते जने जने चित् चिदिति चित् पर्तो जगार जगार प्रत्यञ्चम् प्रत्यञ्चमत्ति मत्ति शीर्ष्णा शीर्ष्णा शिराः शिरः प्रति प्रति दधौ दधौ वरोधम् वरोधमिति वरोधम् आसीन ऊर्ध्वा ऊर्ध्वामुपसि उपसि क्षिणादि न्यङ् उत्तानाम् उत्तानामनो अन्वेति एति भूमिम् भूमिमिति भूमिम् बृहन्नच्छायः अच्छायो अपलाशः अपलाशो अर्वा अर्वा तस्थौ तस्थौ माता माता विषीतः विषीतो अत्ति विसीत इति विसीतः अत्ति गर्भाः गर्भ इति गर्भाः अन्यस्य आवत्संरीहति मीमायकया आभुवानि दाधे धेनुरोधाः सप्तवीरासाः वीरासो अधराद् अधरादुत् उदा आयन् आयन्नष्ट अष्टोत्तरात्तात् उत्तरात्तात् समाजग्मिरन् अजग्मिरन्ते तजिति ते न वा पश्चातात् पश्चातात् स्थिविमन्ताः स्थिविमन्त आयन् स्थिविमन्त यत् स्थिविमन्ताः आयन् दश ततः प्राक् प्राक् सानो वि वितिरन्ति तिरन्त्यश्नाः अश्न इत्यश्नाः दशानामेकम् एकं कपिलम् कपिलम् समानम् समानं तम् तम् हिन्वन्ति कृतावे पार्याय पार्यायेति पार्याय गर्भम् माता सुधीतम् वक्षणा आसु सुधीतमिति सुधीतम् वक्षणास्ववेनन्तम् अवेनन्तम् दुषयन्ति तुषयन्ति बिभर्तीति बिभर्ति पीवा आणम् मेषम् मेषमापचन्त अपचन्त वीराः वीराण्युक्ताः न्युक्ता अक्षाः न्युक्ता इति नियुक्ताः अक्षा अनु दीवे देव आसन् आसन्नित्य आसन् द्वाधनुम् धनुम् बृहतीमप्सु अप्स्वा अन्तः अप्स्वित्यप्सु अन्तः पवित्रवन्त अन्तरित्यन्तः पवित्रवन्ता चरतः पवित्रवन्तेति पवित्रवन्ता चरतः पुनन्ता। पुनन्तेति पुनन्ता विक्रोशनासाः क्रोशनासो विश्वञ्चः विश्वञ्च आयन् पचा आदि नेमाः नेमो नहि पक्षात् पक्षादर्धः अर्ध इत्यर्धः अयं मे देवः देवः सविता तदा आह द्वन्नयित् द्रु अन्नः यद्वः वणवत् सर्पिरन्न इति सर्पिः अन्नः अपश्यं ग्रामं वहमानमारात् आरादा चक्रया स्वधया वर्तमानमिति वर्तमानं सिषक्तिर्यः सिषक्तिरिषक्ति अर्यः प्रयुगा जनानां सद्यः शिष्णा प्रमिनानः प्रमिनानो नवीजान् प्रमिनानजति प्रमिनानः नवीजानिति नवीजान् एतौ मे गावो प्रमरस्य युक्तौ प्रमरस्येति प्रमरस्य युक्तौ मोषु मो इति मो सुप्रसेधीः सेधीर्मुहोः मुहुरित् इन्मामन्धि ममन्धीति ममन्धि आपश्चित् चिदस्य अस्य विनाशन्ति नशन्त्यर्थम् सूराः सूरश्च च मर्क उपारः उपारो बभूवानिति बभूवान् अयं यः यो वज्राः वज्रः पुरुधा विवृत्तो वः विवृत्त इति विवृत्तः अवः सूर्यस्य बृहतः पुरीशात् पुरीशात् श्रव इदेना येना परः परो अन्यदस्ति अस्ति तत् तदव्यथी जरिमाणाः जरिमाणस्तरन्ति तरन्तीति तरन्ति वृक्षे वृक्षे नियाता वृक्षे वृक्षजति वृक्षे वृक्षे नियाता मीमयत् नियतेति नियाता मीमयद्गौः गौस्तदाः ततो वजाः वजः प्रपातान् पतान् पूरुषादाः पुरुषादयति पुरुष अदाः अथेदम् इदं विश्वं भुवानं भजात इन्द्र आय सुन्वत् ऋषाये च शिक्षात् शिक्षति शिक्षात् देवानां माने प्रथमा अधिष्ठन् कृन्तत्र आदेशाम् येषामुपाराः उपारा उदा आयन्नित्या आयन् त्रयस्तपन्ति पृथिवीमानूपाः अनूपा द्वा प्रभोगं वहतः पुरीशमिति पुरीशम् सा ते जीवातोः उत तस्य विद्धि मा स्मैतादृग् एतादृगप अपगुहः गुहः समर्य इति समर्ये आविस्वाह स्वः कृणुते स्वा अरुति स्वाह कृणुते गुहाते बुसं सः स पादुरस्य अस्य निर्निजाः निर्निजो न निर्निजते निराः न मुच्यते इति मुच्यते विश्वो हि ह्या अन्यो अरिः अरिरा आजगाम मम आजगामेत्या आजगाम ममेत् इदः अह श्वशुरो नाजहगाम आजहगाम जगामेति जगाम जक्षीयाद्धानाः धाना उत सोमं पपीयात् स्व आशितः पुनः स्व आशित इति सो आशितः पुनरस्तम् अस्तं जगायादिति जगायात् सरोरोहवत् वृषभः तिग्मशृङ्गो वर्ष्मन् तिग्मशृङ्गजति तिग्मशृङ्गः वर्ष्मन् तस्थौ वरीमन्ना पृथिव्याः पृथिव्या इति पृथिव्याः विश्वेश्वेनम् एनं वृजनेषु पामि यः यो मे मे कुक्षी सुरसो ओमः कुक्षी इति कुक्षी सुरसो ओमः प्रणोति सुरसो ओमजति सुता सो ओमः प्रणोतीति प्रणोति अद्रीणाते ते मन्दिराः मन्दिरा इन्द्र तूयान् सुन्वन्ति सोमान् सोमान् पिबासि त्वमेषाम् एषामित्येषाम् पचन्ति ते वृषभान् अत्सि तेषाम् वृक्षेण चत् यन्मघवन् हूयमानः मघवन्निति मघवन् हूयमान इति हूयमानः इदं सुमे मे जरितः जर्जराचिगिद्धि आचिगिद्धि प्रदीपं शापम् प्रदीपमिति प्रतीपम् शापम् नद्यो वहन्तीति वहन्ति लोपाशः सिंहं प्रत्यञ्चः मत्साः क्रोष्टा अत्सारित्यत्साः क्रोष्टा वराहं निरातक्त अतक्त कक्षादिति कक्षात् कक्षादे त एतदहम् आचीकेतम् चिकेतम् गृत्सस्य पाकस्तपसाः तपसो मनीषामिति मनीषाम् त्वन्नाः नो विद्वान् ऋतुथा ऋतुथेत्यृतुथा विवोचः वोचोऽयम् यमर्धम् अर्धम् ते मघवन् क्षेम्या मघवन्निति मघवन् क्षेम्या धूरिति धूः एवाहि इमाम् माम् तपसम् वर्धयन्ति दिवश्चित् चिन्मे मे बृहतः उत्तराधूः उत्तरेत्युत्तरा धूर्दिधूः पुरो सहस्राणि निशीषामि शिशामि साकमा अशत्रुम् हि इमा मा जनिहिता जजानेति जजान एवाहिमान् तपसम् जज्ञरुग्रम् उग्रम् कर्मन् वृषाणम् कर्मन्निति कर्मन् वृषाणमिन्द्र इन्द्रदेवाः देवा इति देवाः वधीं वृत्रम् वज्रेण मन्दसानोप अपव्रजम् महिना दाशुषे एवम् वमितीवम् देवास आयन् परशूंग्र अबिभ्रन् वना वृश्चन्तो अभिविद्भिः विद्भिरायन् विद्भिरिति विद्भिः आयन्नित्य आयन् निसुद्रुवम् सुद्रुवा अन्दधातः सुद्रुवा अमिति सुद्रुवम् दधातो वक्षणा आसु यत्र कृपीडमनो अनु तद्दहन्ति दहन्ति शशः क्षुरम् प्रत्यञ्चम् जकाराद्रिम् अद्रिम् लोकेन व्याभेदम् अभेदमारात् आरादित्यारात् बृहन्तम् चिदृहते रन्धयानि वयद्वत्सः वत्सो वृषभम् शोषोवान इति शोषोवानः सुपर्ण इत्था सुपर्णजति सुपर्णः इत्था नखमासीषाय सिषायावारुद्धः सिषायेति सिषाय अवारुद्धः परिपदम् अवारुद्ध इत्यवरुद्धः परिपदन्न परिपदपति परिपदम् न सिंह इति सिंहः निरुद्धश्चित् निरुद्ध इति निरुद्धः चिन्महिषः महिषस्तर्ष्यावान् गोधा तर्ष्यावानिति तर्ष्यावान् गोधा तस्मा अयथम् कर्षते तत् एतदित्येतत् तेभ्यो गोधा अयथम् कर्षते तत् एतद्ये ये ब्रह्मणः प्रतिपीयन्ति। प्रतिपीयन्त्यन्नैः प्रतिपीयन्तीति प्रतिपीयन्ति अन्नैरित्यन्नैः सिम उक्ष्णः उक्ष्णो अवसृष्टान् अवसृष्टान् आदन्ति अवसृष्टानित्यवसृष्टान् अदन्ति स्वयं स्वयं बलानि बलानि तन्वाः तन्वशृणानाः शृणाना इति शृणानाः एते शमीभिः शमीभिः सुशमी सुशमी अभूवन् सुशमीति सुशमी अभूवन्ये ये हिन्विरे हिन्विरे तन्वाः तन्वा अस्सोमे सोमाभुक्थैः उक्थैरित्युक्थैः नृवद्वदन् नृवदति नृवद वदन्नुप उपानः नो माहि माहि वाजान् वाजान् दिवि दिवि श्रवाः श्रवो दधिषे दधिषे नाम नाम वीरः वीरयति वीरः वनेन न वा वाजः योनि न्याधायि अधाय चाकन् चाकन् शुचिः शुचिर्वां वां स्तोमाः स्तोमो भुरणौ भुरणावजीगः अजीगरित्यः दीगः यस्येद् इदिन्द्राः इन्द्रः पुरुदिनेषु पुरुदिनेषु होता पुरुदिनेष्विति पुरुदिनेषु होता नृणां नृणां नर्याः नर्यो नृदामः नृदामः क्षपावान् नृतामजतामः क्षपावानिति क्षपावान् हृदे ते अस्याः अस्या उषसाः उषसः प्रापारस्याः अपारस्या नृतौ नृतौ स्याप स्यामृतहमस्य नृतामस्य नृणां नृतामस्य नृतामस्य नृणामिति नृणाम् अनुत्रिशोकाः त्रिशोकः शतम् त्रिशोकइति त्रिशोकाः शतमावाहत् आवाहत् अवहन् नृन् नृन् कुत्सेन कुत्सेन रथाः रथो यः यो असत् असत् ससवान् ससवानिति ससवान् कस्ते ते मदाः मदा इन्द्र इन्द्ररन्त्याः रन्त्यो अभूत् भूद्दुराः दुरो गिराः गिरो अभि अभ्यो उग्रः उग्रो वि विधाव धावेति धाव तद्वाहाः वाहो अर्वाग् अर्वागुप उपहमा मा मनीषा मनीषा आत्वा आत्वा वा शक्यामुपमम् उपमं राधाः उपममित्युपमम् राधो अन्नैः अन्नैरित्यन्नैः तदुद्युम्नम् ओङ्गित्योम् युम्नमिन्द्र इन्द्र त्वावातः त्वावातो नृन् त्वावात इति त्वावातः नृन् गया गया आधिया धिया कारसे करसे गत कन्नाः न आगन् आगन् अगन्नित्यः गन् मित्रो न सत्यः सत्य ऊरुगाय उरुगाय भृत्यै उरुगायेत्योरुगाय भृत्या अन्ने अन्ने समस्य समस्य यत् यदसन् असन् मनीषाः मनीषा इति मनीषाः प्रेराय ईरय सूराः सूरो अर्थम् अर्थं न पारम् पारं ये अस्य अस्य कामम् कामं जनिधा इव ग्मन् जनिधा इवेति जनिधाः इव मन्निति ग्मन् गिरश्च च ये ते तुविजात पूर्वीः तुविजातेति तुविजात पूर्वीर्नराः नरा इन्द्र इन्द्र प्रतिशिक्षन्ति प्रतिशिक्षन्त्यन्नैः प्रतिशिक्षन्तीति प्रतिशिक्षन्ति अन्नैरित्यन्नैः मात्रेणो मात्रे इति मात्रे नुते ते सुमिहिते सुमीते इन्द्र सुमीते इति सुमिहिते इन्द्र पूर्वी पूर्वी द्यौः पूर्वी इति पूर्वी द्योर्मज्मना मज्मना पृथिवी पृथिवी काव्येन काव्येनेति काव्येन वरायते ते घृतवन्तः घृतवन्तः सुदासाः घृतवन्त इति घृतवन्तः सुदासः स्वाद्मन् स्वाद्मन् भवन्तु भवन्तु पीतरे पीतये मधूनि मधूनीति मधूनि आमध्वाः मध्वो अस्मै अस्मा असिचन् असिचन्नमत्रम् अमत्रमिन्द्राय इन्द्राय पूर्णम् पूर्णम् सह स हि सत्यराधाः इति सत्यराधाः स वा आवृधे वरिमण् ववृध इति ववृधे वरिमन्ना पृथिव्याः पृथिव्या अभिक्रत्वा क्रत्वा नर्याः पौंस्यैश्च चेति च व्या आनडिन्द्राः इन्द्रः प्रदानाः स्वोजाः आस्मै स्वोजा इति सु ओजाः आस्मै अस्मै यतन्ते सख्याय पूर्वीर्ति पूर्वीः आस्म स्मारथम् रथम् न प्रधानासु तिष्ठयम् यम् भद्रया सुमत्या चोदया आसे सुमत्येति सुमत्या चोदया आस इति चोदया आसे प्रदेवत्रा ब्रह्माणे देवत्रेति देवत्रा ब्रह्माणे गातुरेतु ये त्वपः अपो अच्छा मनसो न प्रयुक्तिति प्रायुक्ति महीं मित्रस्य वरुणस्य धासिं पृथुज्रयासे रीरधा पृथुज्रयासे रीरधा सुवृत्तिमिति सुवृत्तिम् अध्वर्यवो हविष्मन्तो हि भूताच्छ अच्छापः अपईत हितोषतीः उषतीरोषन्तः उषन्तजत्युषन्तः अवयाः याश्चष्टे अरुणः सुपर्णः सुपर्णगिते सुपर्णः तमास्यध्वम् अस्यध्वमूर्मिम् ऊर्मिमद्य अद्यासुहस्ताः सुहस्ता इति सुहस्ताः अध्वर्यवोपः अपईहिता हिता समुद्रमपान्नपातम् हविषा यजध्वमिति यजध्वम् सवाह वो दददूर्मिम् ऊर्मिमद्य अद्या सुबूतम् तस्मै सुबूतमिति सुबूतम् तस्मै सोमम् मधुमन्दम् सुनोत मधुमन्दमिति मधुमन्दम् सुनोतेति सुनोत यो अनिद्मो दीदायदप्सु अप्स्वा अन्तः अप्स्वित्यप्सु अन्तर्यम् यम् विप्रास ईळाते अध्वरेष्वित्यध्वरेषु अपान्नपात् नपान्मधुमतीः मधुमतीरपः मधुमतीरिति मधुमतीः अपोदाः दायाभिः याभिरिन्द्राः इन्द्रो वावृधे वीर्याय ववृधजते ववृधे वीर्या आयति वीर्याय याभिः सोमाः सोमो मोदाते हर्षाते च कल्याणीभिः कल्याणीभिर्युवतिभिः युवतिभिरिति युवतिभिः न मर्याः मर्य इति मर्याः ता अध्वर्यो अपः अध्वर्यो इत्यध्वर्यो अपो अच्छा अपरा परे एहि इहि यत् यदा आसिञ्चा ओषाधीभिः आसिञ्चा यद्या आसिञ्चाः ओषाधीभिः पुनीतादिति पुनीतात् ये वेद यद्यूने यूने युवतजाः युवतयो नमन्त यत् यदि उषन्नोषतीः उषतीरेति येत्यच्छा अच्छेत्यच्छा सञ्जानते जानते मनसा सञ्चिकित्रे ध्वर्यवाः अध्वर्यवो धिषणापाः आपश्च च देवीः देवीरिति देवीः यो वाः वो वृताभ्यो अगृह्णोत् लोकम् ॐ इत्यो लोकं यः यो वाः वो मह्याः अभिषस्तेरमुञ्चत् अभिषस्तेरित्यभिषस्तेः अमुञ्चदित्यमुञ्चत् तस्मा इन्द्राय मधुमन्तमूर्मिम् मधुमन्तमिति मधुमन्तम् ऊर्मिम् देवमादानम् देवपादानपिति देवपादानं प्रहीणोतना हिनोतनापः आपजत्या आपः प्रास्मै अस्मै हिनोत हिनोत मधोमन्तमूर्मिम् मधोमन्तमिति मधुमन्तम् ऊर्मिम् गर्भाः गर्भो यः योपाः वः सिन्धवो मध्वाः मध्व उत्साह उत्स इत्युत्साह घृतपृष्ठमेड्यम् घृतपृष्ठमिति घृतपृष्ठम् ईड्यामध्वरेषु अध्वरेष्वापाः आपो रेवतीः रेवतीः शृणुता हवम् मे मयतिः मे त्वम् सिन्धवो मत्सरम् मत्सरमिन्द्रपानम् इन्द्रपानमूर्मिम् इन्द्रपानमिति इन्द्रपानम् ऊर्मिम् प्रहेत हेतयः य उभे उभे इयर्ति उभे इत्युभे इयर्तीति इयर्ति मदच्युतमौशानम् मदच्युतमिति मदच्युतम् औशानम् न भोजाम् परि न भोजामिति न भोजाम् परित्रितन्तुम् त्रितन्तुम् विचरन्तम् त्रितन्तुमिति त्रितन्तुम् विचरन्तमुत्सम् विचरन्तमिति विचरन्तम् उत्समित्युत्सम् आवर्वृततीरथ आवर्वृततीरित्यावर्वृततीः अधनो नु द्विधाराः द्विधारा गोषुयुधाः द्विधारा इति द्विधाराः गोषुयुधो न गोषुयुध इति गोषुयुधाः न निजवम् निजवम् चरन्तीः निजवमिति निजवम् चरन्तीरिति चरन्तीः ऋषे जनित्रीः जनित्रीर्भुवानस्य भुवानस्य पत्नीः पत्नीरपः अपो वन्दस्व सवृधाः सवृधः सयोनीः सवृध इति सवृधाः सयोनीरिति स योनीः हिनोदानः नो अध्वरम् देवयज्ञा हिनोत देवयज्ञेति देवयज्ञा हिनोत ब्रह्म सनये धनानाम् धनानामिति धनानाम् ऋतस्य योगे विश्यध्वम् स्यध्वमूधाः ऊधः सृष्टिपरीः सृष्टिपरीर्भूतना सृष्टिपरीर्ति सृष्टिपरीः भूतनास्मभ्यम् अस्मभ्यमापः आपजित्या आपः आपो रेवतीः क्षयाथा हि वस्वाः क्रतुम् च भद्रम् बिभृतामृतम् अमृतम् च चेति च राजश्च स्वपत्यस्य पत्नीः स्वपत्यस्येति स्वपत्यस्य पत्नी सरस्वती तद्गृह्णते पजाः वयो धादिति धात् प्रदियत यदापाः आपो अदृश्रमायतीः आयतीर्घृतम् आयतीरित्या आयतीः घृतम् पजांसि बिभ्रातीर्मधूनि मधूनीति मधूनि अध्वर्युभिर्मनसा अध्वर्युभिरित्यध्वर्योभिः मनसा संविदाना इन्द्राय संविदाना इति संविदानाः इन्द्राय सोमम् सुषूतम् भरन्तीः सुसोतमिति सुहृतम् भरन्तीरिति भरन्तीः एमाः इमा अग्मन् रेवतीर्जीवधन्याः जीवधन्या अध्वर्यवः जीवधन्यायते जीवधन्याः अध्वर्यवः सादयाता सखाय इति सखायः निबर्हिषि धत्तन सोम्यासः सोम्यासोपाम् अपान्नप्त्रा संविदानासा एनाः संविदानास इति संविदानासाः एना इत्येनाः आग्मन्नापाः आप उशतीः उशतीर्बर्हिः बर्हिरेदम् एदम् हिरण्यध्वरे असदन् देवयन्तीः देवयन्तीरिति देवयन्तीः अध्वर्यवः सुनुतेन्द्राय इन्द्राय सोममभूत् अभूत् वः ओङ्गित्यो वः सुषका देवयज्ञा सुषकेति सुषका देवयज्ञेति देवयज्ञा आनाः नो देवानाम्। देवानामुप उपहवेतो वेदुशंसाः शंसो विश्वेभिस्तुरैः तुरैरवासे अवासे यदत्र यदत्रः तेभिर्वयं सुषखायाः सुषखायो भवेम सुसखाय इति सुसखायाः भवेम तरन्तो विश्वा दुरिता दुरितेति दुहिता स्यामेति स्याम परीचित् चिन्मर्ताः मर्तो द्रवीणं ममन्यात् ऋतस्य पथा नमसा विहिवासेत् आविवासेत् विवासेत् विवासेत् उत स्वेन क्रतूना संवहतेत वदेत श्रेयांसं दक्षं मनसा जगृभ्यात् अधा आजधीतिः धीतिरसासृग्रम् अंशा आस्तीर्थे तीर्थेन न दस्ममुप उपहयन्ति यन्त्यूमा आह ऊमा इत्यूमा आह अभ्या आनश्म सुवितस्य शोषं न वे एदसो अमृतानामभूम अभूमेत्यभूम नित्यश्चाकन्यात् स्वपातिर्दमोनाः स्वपातिरिति स्वपातिः दमोना यस्मै आवुदेवः ॐ इत्यों देवः सविता जजानेति जजान भगो वा गोभिः गोभिरर्यमा अर्यमे ईमनज्यात् अनज्यात् सः सो अस्मै चारुः चारुश्छदयदुत उत स्यात् स्यात् इयं सा भूयाः भूया उषसा आमिव क्षाः उषसा आमिवेत्युषसा आम् इव क्षायत् यद्ध क्षुमन्ताः क्षुमन्तः शवासा क्षुमन्त यत् क्षोपन्ताः शवासा समाजन्नति साम् आयन् अस्य स्तुतिं जारितुः जरतुर्भिक्षामानाः भिक्षामाना आनाः न शक्मासाः उपहजन्तु यन्तु वाजाः वाजा इति वाजाः अस्येत् यदेषा एषा सुमतिः पप्रधाना सुमतिर्ति सुमतिः पप्रधाना अभवत् पूर्व्या भूमाना गौः गौरिति गौः अस्य सनीळा असुरस्य सनीळा इति सनीळाः असुरस्य योनौ समान आभरणे भराणे बिभ्रामाणा इति बिभ्रामाणाः किं स्विद्वनं वनङ्कः कौसः ॐ इत्यों स वृक्षः वृक्ष आस यताः यतो द्यावा पृथिवी निष्टदक्षुः द्यावा पृथिवी इति द्यावा पृथिवी निस्तदक्षुर्दीनिः तदक्षुः सन्तस्थाने अदरे सन्तस्थाने इति सान्तस्थाने अदरे इत ऊति अदरे इत्यदरे इत ऊति अह अहनि इत ऊति इति इतः ऊति अह आनि पूर्वीः पूर्वीरुषसाः उषसो जरन्ते ते जरन्त नैतावत् एतावदेन येना परः परो अन्यदस्ति अस्त्युक्षा उक्षा सह सद्यावा पृथिवी बिभर्ति द्यावा पृथिवी इति द्यावा पृथिवी बिभर्ति ते बिभर्ति त्वचं पवित्रं कृणुत स्वधावान् यत् स्वधावानिति स्वधावान् यदि ईं सूर्यं न हरिताः हरितो वहन्तीति वहन्ति स्वेगो न क्षामति अत्येति एति पृथ्वीं मिहं न वाताः वातो विह हवाति वाति भूमेति भूम मित्रो यत्र वरुणो अज्यमानः। अद्यमानोऽग्निः अग्निर्वने वनेन नवी व्यसृष्ट असृष्टशोकम् शोकमिति शोकम् स्तरीर्यत् यत्सूत सूत सद्यः सद्यो अद्यमाना व्यथीः व्यथीरव्यथीः अव्यथे कृणुत कृणुत स्वगोपा स्वगोपेति स्वगोपा पुत्रो यत् यत्पूर्वाः पूर्वः पित्रोः पित्रोर्जनिष्ठ जनिष्ठ शम्याम् शम्याम् गौः गौर्जहकार जगार यत् यद्ध पृच्छान् पृच्छानिति पृच्छान् उत कण्वम् कण्वम् नृषदः पुत्रम् नृषद इति नृषदाः पुत्रमा आहुः आहुरुत उत श्यावः श्यावोधनम् धनमादत्त आदत्त अदत्त वाजी वाजीति वाजी प्रकृष्णाय कृष्णाय रुषात् रुषादपिन्वत अपिन्वतोधाः ऊधर्ऋतम् ऋतमत्र अत्र नगीः नगीरस्मै अस्मा अपीपेत् अपीपेदित्यापीपेत् रसो सुग्मन्त मन्त आधियसानस्य धिरसानस्य सक्षणि सक्षणि वरेभिः वरेभिर्वरान् वराम् अभि अभिषु सुप्रसीदतः प्रसीदतचिति प्रसीदतः अस्माकमिन्द्राः इन्द्र उभयम् उभयम् जुजोषति जुजोषति यत् यत् सोम्यस्य सोम्यस्यान्धासः अन्धासो पुपोधति पुपोधतीति पुपोधति वीन्द्र इन्द्रयासि यासि दिव्यानि दिव्यानि रोचना रोचना विपार्थिवानि पार्थिवानि रतहसा रतहसा पुरुष्टुता पुरुस्तुतेति पुरुस्तुता ये त्वा त्वा वहन्ति वहन्ति मुहोः मुहोरध्वरान् अध्वरान् उप उपते ते सुवन्वन्तु वन्वन्तु भग्वनान् भग्वनान् आराधसाः आराधतचित्याराधताः तदित् इन्मे मे छंसत् छंसद्वपुषः वपुषो वपुष्टरम् वपुष्टरम् पुत्रः वपुस्तरमिति वपोत्तरम् पुत्रो यत् यज्जानम् जानम् पित्रोः पित्रोरधीयाति अधीयतीत्याधीयाति जायापतिम् पतिम् वहति वहति वक्नुना वक्नुना सुमत् सुमत् पुंसः सुमदिति सुमत् पुंस यत् यद्भद्रः भद्रो वाहतुः वहतुः परिष्कृतः परिकृत इति परिकृतः तदित् यत् सधस्थम् सधस्थमभि सधस्थमिति सधस्थम् अभिचारो चारो दीधय दीधय गावाः गावो यत् यच्छासन् शासन् वहतुम् वहतुन्न न धेनवाः धेनवचते धेनवाः माता यत् यन्मन्तोः मन्तुर्यूथस्य यूथस्य पूर्व्या पूर्व्याभि अभिवानस्य वानस्य सप्तधा आतुः सप्तधा आतुरित् सप्तधा आतुरिति सप्तधा आतुः यज्जनाः जन इति जनाः प्रवाह गोच्छ अच्छा आऋचे ऋचे देवयोः देवयुष्पदम् देवयुर्ति देवायोः पदमेकाः एको रुद्रेभिः रुद्रेभिर्याति याति तुर्वणीः तुर्वणिरिति तुर्वणीः जरावा वायेषु येष्वमृतेषु अमृतेषु दावने दावने परि परिवः व ऊमेभ्यः ऊमेभ्यः सिञ्चत सिञ्चता मधु मद्भिरि मधु धीयमानमपागूढम् धीयमानमिति धीयमानम् अपागोढमप्सु अपागोढमित्यपगोढम् अप्सु प्र अप्स्वित्यपसु प्रमे देवानामृतपा उवाच इन्द्रो विद्वाङ्गणुहित्वा आचचक्षते नाहमग्ने अनोषिष्ट आगा अक्षेत्रवित्क्षेत्रविदम् अक्षेत्रविदित्यक्षेत्रवित् क्षेत्रविदम् हि क्षेत्रविदमिति क्षेत्रविदम् ह्यप्राट् अप्राट् सः स प्रैति एति क्षेत्रविदा क्षेत्रविदानोशिष्टः क्षेत्रविदेति क्षेत्रविदा अनोशिष्ट इत्यनुशिष्टः एतद्वै वै भद्रम् भद्रमानुशासनस्य अनुशासनस्योत अनुशासनस्येत्यानुशासनस्य उत श्रुतिम् श्रुतिम् विन्दति विन्दत्यञ्जसीनाम् अञ्जसीनामित्यञ्जसीनाम् अद्येत् यदुप्र ओङ्गित्यों प्राणीत्। आणीदमामन् अमामन्निमा इमाः अहाबीवृतः अबीवृतो अधयत् अबीवृत इत्यभिवृतः अधयन्मातुः मातुरूधाः ऊधयित्यूधाः ये इमेनम् येनमाप आपजरिमा जरिमा युवा आणमहे एलन् अहे एलन् वसुः वसुः सुमना आह सुमना बभूव सुमना इति सुमना आह बभूवेति बभूव एतानि भद्रा भद्रा कलश कलशक्रियाम क्रियाम कुरुश्रवण ददातः कुरुश्रवणेति कुरुश्रवण ददातो मघानि मघानीति मघानि दानयित् यद्वाह वो मघवानः मघवानः सः मघवानगिति मघवानः सो अस्तु अस्त्वयम् अयम् च सोमाः सोमो हृदि हृदयम् यम् बिभर्मि बिभर्मीति बिभर्मि। हरिः ॐ। इति सप्तमाष्टके सप्तमोऽध्यायः। ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றதான இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ், சமஸ்கிருதம், மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ், சமஸ்கிருதம், தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் அளிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விடயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்களுக்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களை சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய ஜெயசங்கரா.